अथ नारायणाष्टकम्। वात्सल्याद्भयप्रदानसमयादार्तार्तिनिर्वापणात् औदार्यादघशोषणाद्गणितश्रेयः पदप्रापणात्। सेव्यः श्रीपतिरेक एव जगतामिते भवन साक्षिणः। प्रह्लादश्च विभीषणश्च किरीटात् पञ्चाल्यहल्याध्रुवः। प्रह्लादास्ति यदीश्वरो वद हरिः सर्वर्थमे दर्शय। स्तम्भे चैवमिति ब्रुवन्तं सुरं तत्राविरासीद्धरिः। वक्षस्तस्य विदारयन्निजनखै वात्सल्यमापादयन्। नार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। श्रीरामोऽत्र विभीषणो यमनघो रक्षो भयादागतः। सुग्रीवानय पालयेन मधुना पौलसत्यमेवागतम्। इत्युक्त्वा भयमस्य सर्वविदितं यो राघवो दत्तवान्। आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः। नरकग्रस्तपदं समुद्धृतकरं ब्रह्मादयो भूसुरा। रक्षन्तामिति दीनवाक्यकरिणं देवेष्वशक्तेषु यः। मा भोषिरीति तस्य नरकहनने चक्रायुधः श्रीधरो। हयार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। भोः कृष्णाच्युतः भोः कृपालय हरे भोः पाण्डवानां सखे। क्वासि क्वासि सुयोधनाद्य प्रहृतां भो रक्ष ममातुराम्। इत्युक्तो क्षयवस्त्रसंभृततनुर्यो पालय द्रौपदीम्। आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः। यत्पादाब्जनखोदकं त्रिजगतां पापौघविध्वंसनं। यन्नामामृतपूरकं च पिबतां संसारसन्तारकम्। पाषाणोऽपि यदङ्घ्रिपङ्कजसा शापान्मुने मूर्छितो। हयार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। पित्रा भ्रातरमुत्तमासनगतं हयोत्राणपादिध्रुवो। दृष्ट्वा तत्सममारुरुक्षुरधिकं मात्रावमानं गतः। यं गत्वा शरणं यदापतपसा हेमाद्रिसिंहासनं। हयार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। आर्त्राविषण्णाः शिथिलाश्च भीता घोरेषु च व्याधिषु वर्तमानाः। संकीर्तय नारायणशब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति। वात्सल्याद्भयप्रदानसमयादार्तार्तिनिर्वापणात् औदार्यादघशोषणाद्गणितश्रेयः पदप्रापणात्। सेव्यः श्रीपतिरेक एव जगतामिते भवन साक्षिणः। प्रह्लादश्च विभीषणश्च किरीटात्
पञ्चाल्यहल्याध्रुवः प्रह्लादास्ति यदीश्वरो वद हरिः सर्वर्तमे दर्शय स्तम्भे चैवमिति ब्रुवन्तं सुरं तत्राविरासीद्धरिः वक्षस्तस्य विदारयन्निजनखै वात्सल्यमापादयन् नार्तत्राणपरायणः स भगवान् नारायणो मे गतिः श्रीरामोऽत्र विभीषणो यमनघो रक्षो भयादागतः सुग्रीवानय पालयेन मधुना पौलसत्यमेवागतम् इत्युक्त्वा भयमस्य सर्वविदितं यो राघवो दत्तवान् आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः नरकग्रस्तपदं समुद्धृतकरं ब्रह्मादयो भूसुरा रक्षन्तामिति दीनवाक्यकरिणं देवेष्वशक्तेषु यः मा भोसिरीति तस्य नरकहनने चक्रायुधः श्रीधरो हयार्तत्राणपरायणः स भगवान् नारायणो मे गतिः भोः कृष्णाच्युतः भोः कृपालय हरे भोः पाण्डवानां सखे क्वासि क्वासि सुयोधनाद्य प्रहृतां भो रक्ष ममातुराम् इत्युक्तो क्षयवस्त्रसंभृततनुर्यो पालय द्रौपदीम् आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः यत्पादाब्जनखोदकं त्रिजगतां पापौघविध्वंसनं यन्नामामृतपूरकं च पिबतां संसारसन्तारकम् पाषाणोऽपि यदङ्घ्रिपङ्कजसा शापान्मुने मूर्छितो हयार्तत्राणपरायणः स भगवान् नारायणो मे गतिः पित्रा भ्रातरमुत्तमासनगतं हयोत्राणपादी ध्रुवो दृष्ट्वा तत्सममारुरुक्षुरधिकं मात्रावमानं गतः यं गत्वा शरणं यदापतपसा हेमाद्रिसिंहासनं हयार्तत्राणपरायणः स भगवान् नारायणो मे गतिः आर्त्राविसन्ननः शिथिलाश्च भीता घोरेषु च व्याधिषु वर्तमानः संकीर्तय नारायणशब्दमात्रं विमुक्तदुःखः सुखिनो भवन्ति वात्सल्याद्भयप्रदानसमयादार्तार्तिनिर्वापणात् औदार्यादघशोषणाद्गणितश्रेयः पदप्रापणात् सेव्यः श्रीपतिरेक एव जगतामिते भवन साक्षिणः प्रह्लादश्च विभीषणश्च किरीटात् पञ्चाल्यहल्याध्रुवः प्रह्लादास्ति यदीश्वरो वद हरिः सर्वर्तमे दर्शय स्तम्भे चैवमिति ब्रुवन्तं सुरं तत्राविरासीद्धरिः वक्षस्तस्य विदारयन्निजनखै वात्सल्यमापादयन्
नार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। श्रीरामोऽत्र विभीषणो यमनघो रक्षो भयादागतः सुग्रीवानय पालयेन मधुना पौलसत्यमेवागतम् इत्युक्त्वा भयमस्य सर्वविदितं यो राघवो दत्तवान् आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः। नरकग्रस्तपदं समुद्धृतकरं ब्रह्मादयो भूसुरा रक्षन्तामिति दीनवाक्यकरिणं देवेष्वशक्तेषु यः मा भोसिरीति तस्य नरकहनने चक्रायुधः श्रीधरो हयार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। भोः कृष्णाच्युतः भोः कृपालय हरे भोः पाण्डवानां सखे क्वासि क्वासि सुयोधनाद्य प्रहृतां भो रक्ष ममातुराम् इत्युक्तो क्षयवस्त्रसंभृततनुर्यो पालय द्रौपदीम् आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः। यत्पादाब्जनखोदकं त्रिजगतां पापौघविध्वंसनं यन्नामामृतपूरकं च पिबतां संसारसन्तारकम् पाषाणोऽपि यदङ्घ्रिपङ्कजसा शापान्मुने मूर्छितो हयार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। पित्रा भ्रातरमुत्तमासनगतं हयोत्राणपादी ध्रुवो दृष्ट्वा तत्सममारुरुक्षुरधिकं मात्रावमानं गतः यं गत्वा शरणं यदापतपसा हेमाद्रिसिंहासनं हयार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। आर्त्राविसन्ननः शिथिलाश्च भीता घोरेषु च व्याधिषु वर्तमानः संकीर्तय नारायणशब्दमात्रं विमुक्तदुःखः सुखिनो भवन्ति। वात्सल्याद्भयप्रदानसमयादार्तार्तिनिर्वापणात् औदार्यादघशोषणाद्गणितश्रेयः पदप्रापणात् सेव्यः श्रीपतिरेक एव जगतामिते भवन साक्षिणः प्रह्लादश्च विभीषणश्च किरीटात् पञ्चाल्यहल्याध्रुवः प्रह्लादास्ति यदीश्वरो वदहरिः सर्वर्थ मे दर्शय स्तम्भे चैवमिति ब्रुवन्तं सुरं तत्राविरासीद्धरिः वक्षस्तस्य विदारयन्निजनखै वात्सल्यमापादयन् नार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। श्रीरामोऽत्र विभीषणो यमनघो रक्षो भयादागतः सुग्रीवानय पालयेन मधुना पौलसत्यमेवागतम् इत्युक्त्वा भयमस्य सर्वविदितं यो राघवो दत्तवान्
आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः। नरकग्रस्तपदं समुद्धृतकरं ब्रह्मादयो भूसुरा रक्षन्तामिति दीनवाक्यकरिणं देवेष्वशक्तेषु यः मा भोसिरीति तस्य नरकहनने चक्रायुधः श्रीधरो हयार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। भोः कृष्णाच्युतः भोः कृपालय हरे भोः पाण्डवानां सखे क्वासि क्वासि सुयोधनाद्य प्रहृतां भो रक्ष ममातुराम् इत्युक्तो क्षयवस्त्रसंभृततनुर्यो पालय द्रौपदीम् आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः। यत्पादाब्जनखोदकं त्रिजगतां पापौघविध्वंसनं यन्नामामृतपूरकं च पिबतां संसारसन्तारकम् पाषाणोऽपि यदङ्घ्रिपङ्कजसा शापान्मुने मूर्छितो हयार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। पित्रा भ्रातरमुत्तमासनगतं हयोत्राणपादिध्रुवो दृष्ट्वा तत्सममारुरुक्षुरधिकं मात्रावमानं गतः यं गत्वा शरणं यदापतपसा हेमाद्रिसिंहासनं हयार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। आर्त्राविसन्ननः शिथिलाश्च भीता घोरेषु च व्याधिषु वर्तमानः संकीर्तय नारायणशब्दमात्रं विमुक्तदुःखः सुखिनो भवन्ति। वात्सल्याद्भयप्रदानसमयादार्तार्तिनिर्वापणात् औदार्यादघशोषणाद्गणितश्रेयः पदप्रापणात् सेव्यः श्रीपतिरेक एव जगतामिते भवन साक्षिणः प्रह्लादश्च विभीषणश्च किरीटात् पञ्चाल्यहल्याध्रुवः प्रह्लादास्ति यदीश्वरो वद हरिः सर्वर्थमे दर्शय स्तम्भे चैवमिति ब्रुवन्तं सुरं तत्राविरासीद्धरिः वक्षस्तस्य विदारयन्निजनखै वात्सल्यमापादयन् नार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। श्रीरामोऽत्र विभीषणो यमनघो रक्षो भयादागतः सुग्रीवानयपालयेन मधुना पौलसत्यमेवागतम् इत्युक्त्वा भयमस्य सर्वविदितं यो राघवो दत्तवान् आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः। नरकग्रस्तपदं समुद्धृतकरं ब्रह्मादयो भूसुरा रक्षन्तामिति दीनवाक्यकरिणं देवेष्वशक्तेषु यः मा भोसिरीति तस्य नरकहनने चक्रायुधः श्रीधरो हयार्तत्राणपरायणः स
स भगवान् नारायणो मे गतिः। भोः कृष्णाच्युतः भोः कृपालय हरे भोः पाण्डवानां सखे क्वासि क्वासि सुयोधनाद्य प्रहृतां भो रक्ष ममातुराम्। इत्युक्तो क्षयवस्त्रसंभृततनुर्यो पालय द्रौपदीम् आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः। यत्पादाब्जनखोदकं त्रिजगतां पापौघविध्वंसनं यन्नामामृतपूरकं च पिबतां संसारसन्तारकम्। पाषाणोऽपि यदङ्घ्रिपङ्कजसा शापान्मुने मूर्छितो हयार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। पित्रा भ्रातरमुत्तमासनगतं हयोत्राणपादी ध्रुवो दृष्ट्वा तत्सममारुरुक्षुरधिकं मात्रावमानं गतः। यं गत्वा शरणं यदापतपसा हेमाद्रिसिंहासनं हयार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। आर्त्राविसन्ननः शिथिलाश्च भीता घोरेषु च व्याधिषु वर्तमानः संकीर्तय नारायणशब्दमात्रं विमुक्तदुःखः सुखिनो भवन्ति। वात्सल्याद्भयप्रदानसमयादार्तार्तिनिर्वापणात् औदार्यादघशोषणाद्गणितश्रेयः पदप्रापणात्। सेव्यः श्रीपतिरेक एव जगतामिते भवन साक्षिणः प्रह्लादश्च विभीषणश्च किरीटात् पञ्चाल्यहल्याध्रुवः। प्रह्लादास्ति यदीश्वरो वदहरिः सर्वर्थमे दर्शय स्तम्भे चैवमिति ब्रुवन्तं सुरं तत्राविरासीद्धरिः। वक्षस्तस्य विदारयन्निजनखै वात्सल्यमापादयन् नार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। श्रीरामोऽत्र विभीषणो यमनघो रक्षो भयादागतः सुग्रीवानय पालयेन मधुना पौलसत्यमेवागतम्। इत्युक्त्वा भयमस्य सर्वविदितं यो राघवो दत्तवान् आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः। नरकग्रस्तपदं समुद्धृतकरं ब्रह्मादयो भूसुरा रक्षन्तामिति दीनवाक्यकरिणं देवेष्वशक्तेषु यः मा भोसिरीति तस्य नरकहनने चक्रायुधः श्रीधरो हयार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। भोः कृष्णाच्युतः भोः कृपालय हरे भोः पाण्डवानां सखे क्वासि क्वासि सुयोधनाद्य प्रहृतां भो रक्ष ममातुराम्। इत्युक्तो क्षयवस्त्रसंभृततनुर्यो पालय द्रौपदीम् आर्तत्राणपरायणः
स भगवान्नारायणो मे गतिः। यत्पादाब्जनखोदकं त्रिजगतां पापौघविध्वंसनं यन्नामामृतपूरकं च पिबतां संसारसन्तारकम्। पाषाणोऽपि यदङ्घ्रिपङ्कजसा शापान्मुने मूर्छितो हयार्त्रत्राणपरायणः स भगवान्नारायणो मे गतिः। पित्रा भ्रातरमुत्तमासनगतं हयोत्रानपादिध्रुवो दृष्ट्वा तत्सममारुरुक्षुरधिकं मात्रावमानं गतः। यं गत्वा शरणं यदापतपसा हेमाद्रिसिंहासनं हयार्त्रत्राणपरायणः स भगवान्नारायणो मे गतिः। आर्त्राविसन्ननः शिथिलाश्च भीता घोरेषु च व्याधिषु वर्तमानः संकीर्तय नारायणशब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति। वात्सल्याद्भयप्रदानसमयादार्तार्तिनिर्वापणात् औदार्यादघशोषणाद्गणितश्रेयः पदप्रापणात्। सेव्यः श्रीपतिरेक एव जगतामिते भवन साक्षिणः प्रह्लादश्च विभीषणश्च किरीटात् पञ्चाल्यहल्याध्रुवः। प्रह्लादास्ति यदीश्वरो वदहरिः सर्वत्र मे दर्शय स्तम्भे चैवमिति ब्रुवन्तं सुरं तत्राविरासीद्धरिः। वक्षस्तस्य विदारयन्निजनखै वात्सल्यमापादयन् नार्तत्राणपरायणः स भगवान्नारायणो मे गतिः। श्रीरामोऽत्र विभीषणो यमनघो रक्षो भयादागतः सुग्रीवानय पालयेन मधुना पौलसत्यमेवागतम्। इत्युक्त्वा भयमस्य सर्वविदितं यो राघवो दत्तवान् आर्तत्राणपरायणः स भगवान्नारायणो मे गतिः। नरकग्रस्तपदं समुद्धृतकरं ब्रह्मादयो भूसुरा रक्षन्तामिति दीनवाक्यकरिणं देवेष्वशक्तेषु यः मा भोसिरीति तस्य नरकहनने चक्रायुधः श्रीधरो हयार्त्रत्राणपरायणः स भगवान्नारायणो मे गतिः। भोः कृष्णाच्युतः भोः कृपालय हरे भोः पाण्डवानां सखे क्वासि क्वासि सुयोधनाद्य प्रहृतां भो रक्ष ममातुराम्। इत्युक्तो क्षयवस्त्रसंभृततनुर्यो पालय द्रौपदीम् आर्तत्राणपरायणः स भगवान्नारायणो मे गतिः। यत्पादाब्जनखोदकं त्रिजगतां पापौघविध्वंसनं यन्नामामृतपूरकं च पिबतां संसारसन्तारकम्। पाषाणोऽपि यदङ्घ्रिपङ्कजसा शापान्मुने मूर्छितो हयार्त्रत्राणपरायणः
स भगवान्नारायणो मे गतिः। पित्रा भ्रातरमुत्तमासनगतं हयोत्रानपादिध्रुवो दृष्ट्वा तत्सममारुरुक्षुरधिकं मात्रावमानं गतः। यं गत्वा शरणं यदापतपसा हेमाद्रिसिंहासनं हयार्त्रत्राणपरायणः स भगवान्नारायणो मे गतिः। आर्त्राविसन्ननः शिथिलाश्च भीता घोरेषु च व्याधिषु वर्तमानः संकीर्तय नारायणशब्दमात्रं विमुक्तदुःखः सुखिनो भवन्ति। वात्सल्याद्भयप्रदानसमयादार्तार्तिनिर्वापणात् औदार्यादघशोषणाद्गणितश्रेयः पदप्रापणात् सेव्यः श्रीपतिरेक एव जगतामिते भवन साक्षिणः प्रह्लादश्च विभीषणश्च किरीटात् पञ्चाल्यहल्याध्रुवः। प्रह्लादास्ति यदीश्वरो वद हरिः सर्वर्थमे दर्शय स्तम्भे चैवमिति ब्रुवन्तं सुरं तत्राविरासीद्धरिः। वक्षस्तस्य विदारयन्निजनखै वात्सल्यमापादयन् नार्तत्राणपरायणः स भगवान्नारायणो मे गतिः। श्रीरामोऽत्र विभीषणो यमनघो रक्षो भयादागतः सुग्रीवानय पालयेन मधुना पौलसत्यमेवागतम् इत्युक्त्वा भयमस्य सर्वविदितं यो राघवो दत्तवान् आर्तत्राणपरायणः स भगवान्नारायणो मे गतिः। नरकग्रस्तपदं समुद्धृतकरं ब्रह्मादयो भूसुरा रक्षन्तामिति दीनवाक्यकरिणं देवेष्वशक्तेषु यः मा भोसिरीति तस्य नरकहनने चक्रायुधः श्रीधरो हयार्त्रत्राणपरायणः स भगवान्नारायणो मे गतिः। भोः कृष्णाच्युतः भोः कृपालय हरे भोः पाण्डवानां सखे क्वासि क्वासि सुयोधनाद्य प्रहृतां भो रक्ष ममातुराम् इत्युक्तो क्षयवस्त्रसंभृततनुर्यो पालय द्रौपदीम् आर्तत्राणपरायणः स भगवान्नारायणो मे गतिः। यत्पादाब्जनखोदकं त्रिजगतां पापौघविध्वंसनं यन्नामामृतपूरकं च पिबतां संसारसन्तारकम् पाषाणोऽपि यदङ्घ्रिपङ्कजसा शापान्मुने मूर्छितो हयार्त्रत्राणपरायणः स भगवान्नारायणो मे गतिः। पित्रा भ्रातरमुत्तमासनगतं हयोत्रानपादिध्रुवो दृष्ट्वा तत्सममारुरुक्षुरधिकं मात्रावमानं गतः। यं गत्वा शरणं यदापतपसा हेमाद्रिसिंहासनं हयार्त्रत्राणपरायणः
स भगवान्नारायणो मे गतिः। आर्त्राविसन्ननः शिथिलाश्च भीता घोरेषु च व्याधिषु वर्तमानः संकीर्तय नारायणशब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति। वात्सल्याद्भयप्रदानसमयादार्तार्तिनिर्वापणात् औदार्यादघशोषणाद्गणितश्रेयः पदप्रापणात् सेव्यः श्रीपतिरेक एव जगतामिते भवनसाक्षिणः प्रह्लादश्च विभीषणश्च किरीटात् पञ्चाल्यहल्याध्रुवः। प्रह्लादास्ति यदीश्वरो वदहरिः सर्वर्थमे दर्शय स्तम्भे चैवमिति ब्रुवन्तं सुरं तत्राविरासीद्धरिः वक्षस्तस्य विदारयन्निजनखै वात्सल्यमापादयन् नार्तत्राणपरायणः स भगवान्नारायणो मे गतिः। श्रीरामोऽत्र विभीषणो यमनघो रक्षो भयादागतः सुग्रीवानय पालयेन मधुना पौलसत्यमेवागतम् इत्युक्त्वा भयमस्य सर्वविदितं यो राघवो दत्तवान् आर्तत्राणपरायणः स भगवान्नारायणो मे गतिः। नरकग्रस्तपदं समुद्धृतकरं ब्रह्मादयो भूसुरा रक्षन्तामिति दीनवाक्यकरिणं देवेष्वशक्तेषु यः मा भोसिरीति तस्य नरकहनने चक्रायुधः श्रीधरो हयार्तत्राणपरायणः स भगवान्नारायणो मे गतिः। भोः कृष्णाच्युतः भोः कृपालय हरे भोः पाण्डवानां सखे क्वासि क्वासि सुयोधनाद्यप्रहृतां भो रक्ष ममातुराम् इत्युक्तो क्षयवस्त्रसंभृततनुर्यो पालय द्रौपदीम् आर्तत्राणपरायणः स भगवान्नारायणो मे गतिः। यत्पादाब्जनखोदकं त्रिजगतां पापौघविध्वंसनं यन्नामामृतपूरकं च पिबतां संसारसन्तारकम् पाषाणोऽपि यदङ्घ्रिपङ्कजसा शापान्मुने मूर्छितो हयार्तत्राणपरायणः स भगवान्नारायणो मे गतिः। पित्रा भ्रातरमुत्तमासनगतं हयोत्राणपादी ध्रुवो दृष्ट्वा तत्सममारुरुक्षुरधिकं मात्रावमानं गतः यं गत्वा शरणं यदापतपसा हेमाद्रिसिंहासनं हयार्तत्राणपरायणः स भगवान्नारायणो मे गतिः। आर्त्राविसन्ननः शिथिलाश्च भीता घोरेषु च व्याधिषु वर्तमानः संकीर्तय नारायणशब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति। वात्सल्याद्भयप्रदानसमयादार्तार्तिनिर्वापणात्
औदार्यादघशोषणाद्गणितश्रेयः पदप्रापणात् सेव्यः श्रीपतिरेक एव जगतामिते भवन साक्षिणः प्रह्लादश्च विभीषणश्च किरीटात् पञ्चाल्यहल्याध्रुवः प्रह्लादास्ति यदीश्वरो वदहरिः सर्वर्थ मे दर्शय स्तम्भे चैवमिति ब्रुवन्तं सुरं तत्राविरासीद्धरिः वक्षस्तस्य विदारयन्निजनखै वात्सल्यमापादयन् नार्तत्राणपरायणः स भगवान् नारायणो मे गतिः श्रीरामोऽत्र विभीषणो यमनघो रक्षो भयादागतः सुग्रीवानय पालयेन मधुना पौलसत्यमेवागतम् इत्युक्त्वा भयमस्य सर्वविदितं यो राघवो दत्तवान् आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः नरकग्रस्तपदं समुद्धृतकरं ब्रह्मादयो भूसुरा रक्षन्तामिति दीनवाक्यकरिणं देवेष्वशक्तेषु यः मा भोसिरीति तस्य नरकहनने चक्रायुधः श्रीधरो हयार्तत्राणपरायणः स भगवान् नारायणो मे गतिः भोः कृष्णाच्युतः भोः कृपालय हरे भोः पाण्डवानां सखे क्वासि क्वासि सुयोधनाद्य प्रहृतां भो रक्ष ममातुराम् इत्युक्तो क्षयवस्त्रसंभृततनुर्यो पालय द्रौपदीम् आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः यत्पादाब्जनखोदकं त्रिजगतां पापौघविध्वंसनं यन्नामामृतपूरकं च पिबतां संसारसन्तारकम् पाषाणोऽपि यदङ्घ्रिपङ्कजसा शापान्मुने मूर्छितो हयार्तत्राणपरायणः स भगवान् नारायणो मे गतिः पित्रा भ्रातरमुत्तमासनगतं हयोत्राणपादिध्रुवो दृष्ट्वा तत्सममारुरुक्षुरधिकं मात्रावमानं गतः यं गत्वा शरणं यदापतपसा हेमाद्रिसिंहासनं हयार्तत्राणपरायणः स भगवान् नारायणो मे गतिः आर्त्राविसन्ननः शिथिलाश्च भीता घोरेषु च व्याधिषु वर्तमानः संकीर्तय नारायणशब्दमात्रं विमुक्तदुःखः सुखिनो भवन्ति वात्सल्याद्भयप्रदानसमयादार्तार्तिनिर्वापणात् औदार्यादघशोषणाद्गणितश्रेयः पदप्रापणात् सेव्यः श्रीपतिरेक एव जगतामिते भवन साक्षिणः प्रह्लादश्च विभीषणश्च किरीटात् पञ्चाल्यहल्याध्रुवः प्रह्लादास्ति यदीश्वरो वदहरिः सर्वर्थ मे दर्शय
स्तम्भे चैवमिति ब्रुवन्तं सुरं तत्राविरासीद्धरिः वक्षस्तस्य विदारयन्निजनखै वात्सल्यमापादयन् नार्तत्राणपरायणः स भगवान् नारायणो मे गतिः श्रीरामोऽत्र विभीषणो यमनघो रक्षो भयादागतः सुग्रीवानय पालयेन मधुना पौलसत्यमेवागतम् इत्युक्त्वा भयमस्य सर्वविदितं यो राघवो दत्तवान् आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः नरकग्रस्तपदं समुद्धृतकरं ब्रह्मादयो भूसुरा रक्षन्तामिति दीनवाक्यकरिणं देवेष्वशक्तेषु यः मा भोसिरीति तस्य नरकहनने चक्रायुधः श्रीधरो हयार्तत्राणपरायणः स भगवान् नारायणो मे गतिः भोः कृष्णाच्युतः भोः कृपालय हरे भोः पाण्डवानां सखे क्वासि क्वासि सुयोधनाद्य प्रहृतां भो रक्ष ममातुराम् इत्युक्तो क्षयवस्त्रसंभृततनुर्यो पालय द्रौपदीम् आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः यत्पादाब्जनखोदकं त्रिजगतां पापौघविध्वंसनं यन्नामामृतपूरकं च पिबतां संसारसन्तारकम् पाषाणोऽपि यदङ्घ्रिपङ्कजसा शापान्मुने मूर्छितो हयार्तत्राणपरायणः स भगवान् नारायणो मे गतिः पित्रा भ्रातरमुत्तमासनगतं हयोत्राणपादी ध्रुवो दृष्ट्वा तत्सममारुरुक्षुरधिकं मात्रावमानं गतः यं गत्वा शरणं यदापतपसा हेमाद्रिसिंहासनं हयार्तत्राणपरायणः स भगवान् नारायणो मे गतिः आर्त्राविसन्ननः शिथिलाश्च भीता घोरेषु च व्याधिषु वर्तमानः संकीर्तय नारायणशब्दमात्रं विमुक्तदुःखः सुखिनो भवन्ति। इति श्री नारायणाष्टकं सम्पूर्णम्।